नमस्सभायै शुभसायम्। उपवासः इति साप्ताहिकविषये किञ्चित् वक्तुम् इच्छामि अहम्। जीवने वयं कस्याः अपि शक्तेः उपासनां कुर्मः एव। उपासना नाम शक्तेः समीपम् उपविश्य तस्याः विषये चिन्तनं, मननं वा। उपवासः इति पदस्य अपि अर्थः समानः एव इति मे मतिः। उपवासः नाम शक्तेः समीपम् उषित्वा तस्याः स्वरूपस्य ध्यानं, चिन्तनं, मननम् इति। वयम् उपवासं कुर्मः नाम किं कुर्मः? जीवने यद् आवश्यकं नाम बुभुक्षा, पिपासा, अन्यानि नित्यकर्माणि, एतानि सर्वाणि विहाय केवलं शक्तेः समीपम् उषित्वा तस्याः स्वरूपविषये, तस्याः विषये एव ध्यानं, मननं, तथा अस्माकं मनसः शक्त्या सह तादात्म्यं साधयामः। एतस्य एव अर्थः उपवासः इति मम मतिः अस्ति। किन्तु आधुनिककाले तु उपवासः इति पदस्य परिवर्तनमेव जातमस्ति। जनाः उपवासः नाम केवलं भिन्नभिन्नव्यञ्जनानि खादित्वा, तस्य आस्वादनं कृत्वा, शक्तेः स्वरूपस्य चिन्तनं तु दूरमेव स्थापयन्ति। किन्तु तेन कोऽपि लाभः भवति इति नास्ति। आयुर्वेददृष्ट्या यदि चिन्तनं कुर्मः तर्हि मासे एकवारं तु सर्वस्य नाम यानि अवयवानि ये अवयवाः सन्ति तेषां कृते किञ्चित् कालं यावत् विरामः आवश्यकः। अतः लङ्घनं करणीयं। लङ्घनं नाम किमपि न खादनीयं, केवलं पेयं पानीयं, नाम किं फलस्य रसः भवतु, नो चेत् जलं, केवलं जलं पातव्यम् इति। तेन स्वास्थ्यस्य रक्षणमपि भवति। नाम उपवासस्य महत्त्वं जनाः सम्यक्तया जानन्तु। तत् उपवासस्य महत्त्वं ज्ञात्वा तस्य आचरणं कुर्युः। धन्यवादः।